ओम ओम यं ब्रह्मा वरुणेन्द्र रुद्रमरुतस्तुनवन्ति दिव्यैस्तवैर्वेदैः साङ्गपदक्रमोपनिषदैर्गायन्ति यं सामगाः ध्यानावस्थिततगतेन मनसा पश्यन्ति यं योगिनो यस्यान्तन्न विदुःसुरासुरगणाः देवाय तस्मै नमः। गुरुर्ब्रह्मा गुरुर्विष्णुः गुरुर्देवो महेश्वराय गुरुः साक्षात् परब्रह्म तस्मै श्री गुरवे नमः। सद्गुरु साईनाथ देवताभ्यो नमः। सायंकाले ध्यानं समर्पयामि अधचरणकमले चन्दनं त्वाङ्गन्धर्वा अघनोस्त्वां इन्द्रस्त्वां बृहस्पतिः त्वामोघधे सोमो राजा विद्वान् निक्षमादमुच्यत। चन्दनं समर्पयामि चन्दनस्योपरि अक्षतान् समर्पयामि। अहिरिव भोगैः व्रजे देवाहुञ्जाय हेतिं परिबाधमानः हस्तघ्नोऽभ्यशवाभ्ययोनानि विद्वान् पुमान् पुमाग्रसंपरिबातुभ्यशवदाः सकल सौभाग्य मांगलिक द्रव्यानि समर्पयामि। अबीरं गुलालं समर्पयामि। अधरुदुकालोदभवपुष्पं माल्यादेन सुगन्धेन मालत्यादिनि वय प्रभो मयार्दानि पूजार्थं पुष्पाणि प्रतिगृह्यताः। ऋतुकालोदभवचरणकमले पुष्पं समर्पयामि। सद्गुरो साईनाथ देवताभ्यो नमः। अथ सायंकाले नैवेद्यार्थे उपहार नैवेद्यं निवेदयामि।